शरीरव्यापकत्वं भवति अथवा सम्पूर्णब्रह्माण्डव्यापकत्वं वा भवति। प्राणस्य वायुवात्मकत्वात् सम्पूर्णब्रह्माण्डं व्याप्नोति स्वशरीरं व्याप्नोति। जी समझ रहा। प्राणाग्निहोत्रे तत् अस्मिन् सकलशरीरव्यापिनि सकल अंगुष्ठपरिमाणत्वं सकलशरीरव्यापिनि प्राणेऽपि न सम्भवति। तो यतो हि प्राणे वायुवात्मकत्वात् तस्य अंगुष्ठं वा कश्चित् अंगुष्ठं वा हस्तं वा अर्धनी वा इति तत्र निर्देशः न सम्भवति। प्राणस्य कश्चित् आकृतिः न भवति। आकृत्याभावात् प्राणः अंगुष्ठमात्रं व्याप्नोति। जी।
तत्रता म्यूट् वर्तते स्वामिकृतः। इदानीं अच्छा, सर्वे जना उपस्थिताः? जी हाँ। ओहो। भवान् स्वगृहं प्राप्तः? शिवमणि जी, अच्छा, रिकॉर्डिंग तो भवति। रिकार्डिंग भवति स्वामिकृतः। ननु परिमाणत्वं सकलशरीरव्यापिनि प्राणेऽपि न सम्भवति। अंगुष्ठसमाश्रयणोपाधिकं तु तद्ब्रह्मण्यपि न सम्भवति। पूर्वपक्षे पूर्वपक्षिणः प्रोक्तं यत् अंगुष्ठमात्रत्वं प्राणे न सम्भवति, तो तद्वत् ब्रह्मणि अपि न सम्भवति। तो ब्रह्मणि अपि न सम्भवति इति चेत् ब्रह्मणि मुख्यस्य अंगुष्ठसमाश्रयस्य असम्भवेन तदुपाधिकस्य तस्य ब्रह्मणि अनुपपत्तेः। ब्रह्मणि तत् कथं न सम्भवति? मुख्यस्य अंगुष्ठसमाश्रयणस्य असम्भवः। ब्रह्मणः सर्वव्यापकत्वे अंगुष्ठमात्रे तस्य स्थितिः तावत् परिमितः ब्रह्म न भवितुमर्हति। तदुपाधिकस्य तस्य ब्रह्मणि अनुपपत्तिः। अंगुष्ठावच्छेदोपाधिकस्य तस्य ब्रह्मणि सम्भवेऽपि तो तत्र ब्रह्मणः सर्वव्यापकत्वे अंगुष्ठे न भवति इति केन निवारितम्? अंगुष्ठेऽपि ब्रह्मणः व्याप्तिर्भवति। मुख्यस्य अंगुष्ठसमाश्रयणस्य असम्भवेन तदुपाधिकस्य तस्य ब्रह्मणि अनुपपत्तेः। तो तत्र मुख्यस्य अंगुष्ठसमाश्रयत्वं ब्रह्मणः मुख्यत्वं न भविष्यति। तावत् मात्र देशपरिमिते व्यापकत्वात् एव ब्रह्मणः तत् अंगुष्ठे भवति। आगमशास्त्रे लिख्यते चैत्यमानेषु देहादिषु अपि चिदात्मैक्यप्रतिपत्तिदार्ढ्यं जीवनमुक्ति। चिदात्मैक्यप्रतिपत्तिदार्ढ्ये चैत्यमाने अंगुष्ठादिषु अपि एवं भविष्यति। आगमसिद्धान्ते दक्ष पादाङ्गुष्ठे भवति कालाग्निरुद्रः। कालाग्निरुद्रस्य एव ब्रह्मरूपत्वं भवति। तस्य सर्वसंहारकत्वम् अपि भवति और तस्यापि सर्वात्मकत्वं ब्रह्मात्मकत्वं भविष्यति। किन्तु अत्र अंगुष्ठ इति पदेन प्रायशः पादाङ्गुष्ठं न स्वीक्रियते। अंगुष्ठपरिमितम् इति केवलम् अंगुष्ठमात्रम्, अंगुष्ठावच्छेदोपाधिः एव तावत् स्वीक्रियते। अंगुष्ठावच्छेदोपाधिकस्य तस्य ब्रह्मणि सम्भवेऽपि अत्र समाश्रितः इति समाश्रयणोपाधिकस्यैव तत्र ग्राह्यत्वात् अंगुष्ठमात्रः पुरुषः अंगुष्ठं च समाश्रितः। तो मात्रम् इति स्वल्पत्व व्यपेक्षया मातृत्वं प्रोक्तम्। अंगुष्ठं समाश्रयति इति अंगुष्ठमात्रं समाश्रयति अंगुष्ठाश्रितः। तो तत् मुख्ये ब्रह्मणि तत् न उपपन्नम्। न च अक्ष्याधारत्वम् इति अक्ष्याधारत्वम् इव अंगुष्ठसमाश्रयणम् अमुख्यं ग्राह्यम्। अक्ष्याधारत्वम् अत्र इदानीं व्यावर्तितम् अक्ष्याधारत्वम् अमुख्यत्वम्। अत्र सर्वाधारत्वात् केवलम् अक्षमात्रैक आधारत्वं अक्षणे दक्षिणे क्षणे तस्य आधारत्वं तद्वत् इहापि अंगुष्ठमात्रसमाश्रयणम् अंगुष्ठसमाश्रयणम् अमुख्यं ग्राह्यम्। तथा इह अमुख्यग्रहणहेत्वाभावात्। ये पूर्वपक्षः तत्र अंगुष्ठसमाश्रयणम् अमुख्यं न ग्राह्यम् इति पूर्वपक्षः इति सिद्धान्तः। तत्र अमुख्यग्रहणहेतुः अभावात् अमुख्यग्रहणहेतुरत्र नास्ति, अतैव अमुख्यग्रहणम् अत्र नापि स्यात्। ईशः सर्वस्य जगतः इत्यस्य धारणेन पतनाभावं सम्पाद्य, ये धारणं नाम पतनादि विरोधः। पतनाभावं सम्पाद्य स्थानासनगमनादिषु सर्वेषामपि देहात् नियच्छति प्राणे अपि उपपत्तिः। ईशनं येषां मते ईशनं नाम
धारणं व्यापनं च नियमनं च धारणं नियमनं व्यापनं तद्भवति ईशनं। तो ईशः सर्वस्य जगतः तत्र धारयति धारणादि व्यापारेण पतनाभावं सम्पाद्य स्थानासनगमनादिषु सर्वेषामपि देहात् नियच्छति प्राणे अपि उपपत्तिः। निष्प्राणः किमपि न कर्तुं शक्नोति, किमपि कर्तुं न शक्नोति। ईशानम् अस्य जगतः सुवर्दृशमीशानमिन्द्र तस्तुषः जगतस्तस्तु जगतस्तस्तु वरदृशमीशानम् इन्द्र तस्तुष। एकाचित् श्रुतिः अत्र उदाहरिता। ईशानमस्य जगतस्थस्तुखश्च इन्द्रतस्तुखः। ये अस्माकं वेदे तु तमीशानं जगतस्थस्तुखश्च तमीशानं जगतस्थस्तुखश्च किं वर्तते? तमीशानं जगतस्तस्तुखश्च जगतः सुवर्दृशम् ईशानमिन्द्र तस्तुख इति निर्दिष्टस्य स्थावरप्रतिद्वन्द्विजङ्गममात्रपरतया जगत् शब्दस्य प्रयुक्ततया तद् जगत् इत्यस्मिन् जगत्यां जगत्यस्मिन् गमलिरी धातुः गत्यर्थः धातुः वर्तते, गम धातुः वर्तते जगत् इत्यस्मिन्। जगत् इत्यस्य जगत् शब्दस्य प्रयुक्ततया तथा इहापि कार्यसामान्यपरत्वम् अपहाय जंगममात्रपरत्वाभ्युपगमो उपपत्तेः। तस्य कार्यसामान्यपरत्वेऽपि वचनपदात् प्राणस्यापि सर्वजगदीश्वरत्वोपपत्तेश्च। ब्रह्मप्रकरणे सर्वैश्वर्यश्रवणादेव हि ब्रह्मणः तदभ्युपगम्यते। इह प्राणे निविष्टो अमृतं जुहोमि इत्यादि मंत्रो उपक्रमे प्राणप्रकरणे अस्मिन् ईशः सर्वस्य जगत इति श्रवणे जागृति प्राणस्य अपि किमिति तन्नाभ्युपगन्तव्यम्। मंत्र अग्निहोत्र मंत्रेषु प्राणे निविष्टो अमृतं जुहोमि शिवो मा प्रविशा प्रदाहाय स्वाहा इत्यादिभिः इत्यादि मंत्रेभ्यः प्राणप्रकरणे अस्मिन्नपि ईशः सर्वजगतः इति श्रवणे जागृति प्राणस्यापि किमिति तन्नाभ्युपगन्तव्यम्। प्राणस्य ईश्वरत्वं कथं नाभ्युपगम्यते? अस्यापि ब्रह्मणैव महामहिमा श्रूयते। उपनिषु अवोजं प्राणः प्राणो ब्रह्मकं ब्रह्म इत्यादि। यथा च यथा वा अरानाभौ समर्पिता एवं अस्मिन् प्राणे सर्वं समर्पितम् इति भूमविद्यायां सर्वाधारत्वं प्राणस्य श्रूयते एव। तथा प्राणो ह पिता प्राणो माता प्राणो भ्राता प्राणः सखः प्राण आचार्यः। अस्य कथा भवता ज्ञायते शिवमणि उपाध्याय जी, शिवमणि त्रिपाठी जी। देखो जीवन ने यदि कश्चित् स्वमातरं पितरं वा किंचिदपि दहेत तस्य सदुवाकार कुट्यते। मृते सति तयैव तत्र पितृवनादो नीत्वा तम अग्निना दहति तेषां शरीराणि। तो यावत् प्राणः आसीत् तावत् किमपि कर्तुं न शक्यते। यदापि अवहेलनया स तु महत् सर्वेभ्यः शप्तः भवति। यदि प्राणापाय प्राणार्थे तमेव मातरं तमेव पितरं दहति। तो कः पिता कः माता कश्च भ्राता? प्राण एव माता प्राण एव पिता प्राण एव भ्राता इति उपनिषत्सु निसिद्धान्वितम्। प्राणो ह पिता प्राणो माता प्राणो भ्राता प्राणस्वसा प्राण आचार्य इति हितप्रवर्तकत्वरक्षकत्वादि गुणयोगात् पितृमात्रात्यात्मना रूपणं दृश्यते। तो इहापि प्राणसंवादादिषु अपि प्राणस्य भूयांसि महामहिम श्रवणानि। एवं च विश्वभुग् इति विशेषणं विश्वं भुनक्ति इति पालयति। भुज धातोः पालनार्थं भवति। भुजो अनवने एकं सूत्रं वर्तते। भुजो नवन जी शीर्षण आत्मनेपदं भुङ्क्ते महिं भुङ्क्ते इति तेन त्यक्तेन भुञ्जीता मा गृधा कस्यचित् धनम्। जी तेन त्यक्तेन भुञ्जीता यत् पालयेधा इति अर्थः कृतम् अस्माकम् आचार्ये। जी भुजो अनवने रखते
अतो आत्मनेपदं पुङ्क्ते इति महीं भुनक्ति पालयति पालयति तद् यथा अपगते मृते वा मृतगादीन् स्वामी न पालयति। मा गृहः कस्यचित् धनम् अस्मिन् भुज विश्वभोग इति विशेषणं विश्वं भुनक्ति पालयति इति अर्थतया प्राणं सुयोज्यम् इति स्पष्टमेव। प्राणस्य भुजे अभ्यवहारार्थत्वे न असंगतिः। भुज धातोः अभि अव्यवहारार्थेऽपि यदि अव्यवहारार्थे भुज धातुः नियुज्यते तर्हि अपि असंगतिः नास्ति। पंचवृत्तेः प्राणस्य सकल प्राणाहुति उद्देश्यत्वात् अत्तारो वह्निमरुता मारुताओ इति श्रवणाच्च इति भावः। सर्वथा यदि जगद शब्दो जंगमपरः कार्यसामान्यो वा यदि भुजिः पालनार्थः अदनार्थो वा सर्वथा अपि अंगुष्टमात्र प्राणः तल्लिंग प्रकरणयोर्बाधका भावात् इति भावः। परमेश्वर एव प्राणस्य तत्लिंगत्वे ब्रह्मलिंगत्वे कश्चित् बाधकः न प्राप्यते। बाधकाभावात् प्राण एव परमेश्वर एव प्राण। जगद शब्दो अत्र रूढ्या भूतादिषु लोकेषु वा वर्तते। यत्किंच जगत्यां जगत् ईशानः सर्व जगतः ईश्वरः सर्व जगतः अस्मिन् जगद शब्दः रूढ्या भूतादिषु लोकेषु वा वर्तते। रूढि सम्भवे योग ग्रहणात् योगात्। विश्व शब्दश्च भुजि विषयत्व योग्य सामस्त्यपरः न तु प्राणाहुति सामस्त्यपरः। विश्वभुगिति प्राणाहुति सामस्त्यपरः। अत्र प्राणाहुति भूरग्नि प्राण भुव वायुविन्दरिक्षाय स्वः आदित्याय महाचंद्रमसि दिग्भ्यश्च स्वाहा। तत्र भूर्वस्व महाजन तव केशांचिन्वते एकाहुतिः सर्वान् व्याहरतीनुच्चार्य अंतिमा आहुति दीयते। तो तत्र प्राणाहुति सामस्त्यपरः विश्व शब्दः न भवति संकूचे कारणाभावात्। तो विश्वभोक्ति पदेन किं निर्दिष्टं न च सर्वलोकेश्वरत्वं विश्वभोक्तृत्वं च ब्रह्मणि एव प्राणेऽपि अभ्युपगन्तुं शक्यते। तत्र लोकेश्वरत्वं धारणत्वादि तत्र पतनादि विरोधित्वात् धारणादिभ्यः लोके सर्वलोकेश्वरत्वम् ईशत्वं वरं स्यात्। विश्वभोक्तृत्वम् अपि तत्र वरं स्यात्, किन्तु ब्रह्मणि एव प्राणेऽपि अभ्युपगन्तुं न शक्यते। प्रतिवशाद् अभ्युपगम्यात् अभ्युपगम्यताम् इति चेत् न। अभ्युपगन्तुं यदि प्राणशब्दे विश्वभोक्तृत्वम् और सर्वलोकेश्वरत्वं यदि युक्त्या न स्वीक्रियते तो श्रुति वर्तते। श्रुतिबलात् एवं स्वीक्रियते। अत्र श्रुतिबलात् कथम् इंद्रो यातो अवसितस्य राजा आत्वा विशन्तिन्दवः समुद्रमिव सिन्धवः नत्वाम् इन्द्रातिरिच्यते। अनया श्रुत्या इन्द्रादिषु अपि तयोरभ्युपगन्तव्यत्वेन तयोः विश्वभोक्तृत्व सर्वलोकैर्लोकेश्वरत्वयोरभ्युपगन्तव्यत्वे इन्द्रादिषु अपि प्राणे अपि तत् कथं अभ्युपगम्यते। तयोरभ्युपगन्तव्यत्वेन अव्यवस्था प्रसंगात् प्राणे तयोरसंभवाच्च न त्वाम् इन्द्रातिरिच्यते इत्यादि श्रुत्यनुसारे इन्द्रादिषु अपि तयोः अभ्युपगन्तव्यत्वेन अव्यवस्था। यदि इन्द्रादिषु अपि इन्द्रो यातो अवसितस्य राजा आत्वा विशन्तिन्दवः त्वा आविष्टिन्दवः आविशन्तु समुद्रमिव सिन्धवः। ये समुद्रमिव समुद्र सिन्धु इत्यनयोः कः भेदः? सिन्धु इति नदपर्यायः अपि भवति। सिन्धुः समुद्रमिव सिन्धु। यत् समुद्र इति पदेन महासमुद्रः, सिन्धवः इति ये भवन्ति लघुमानाः सिन्धवः।
नत्वम् इन्द्रातिरिच्यते इति श्रुत्या तयोरभ्युपगन्तव्यत्वेन अव्यवस्था प्रसंगात्। यदि इंद्रादिषु अपि विश्वभोक्तृत्वं सर्वलोकेश्वरत्वं स्यात् चेत् तर्हि अनवस्था प्रतीयते प्राणे तयोरसंभवात् च। अतएव मुख्ये ब्रह्मणि सर्व तत्र इन्द्रेऽपि तत् स्यात् इति। यदि इन्द्रेऽपि भवति और मुख्ये ब्रह्मणि परमेश्वरेऽपि भवति तर्हि उभयोः तत्र किं सद्वितीयत्वात् तत्र एकस्यैव नानात्वं सर्वलोकेश्वरत्वं लोकेश्वराणामपि सद्वितीयत्वम् और अपरः किम् आसीत् सद्वितीयत्वं विश्वभोक्तृत्वे विसद्वितीयत्वाशङ्का स्यात् प्राणे तयोरसंभवात्। अनया युक्त्या प्राणे अपि तयोः अर्थात् विश्वभोक्तृत्व सर्वलोकेश्वरत्वयोः संभवः न भवति। एतस्मात् जायते प्राण इति ब्रह्मसिद्ध्यत्वेन न प्राणेन नापानेन मर्त्यो जीवति कश्चन इत्यादि श्रुतिभिः प्राणस्य विश्वभोक्तृत्वं सर्वेश्वरत्व निरुध्यते सर्वत्र उपनिषदादिषु। कथम् अयम् असंकुचित सकल जगद अनपेक्षेषिता स्यात्। श्रुतिः ब्रवीति न प्राणेन नापानेन मर्त्यो जीवति कश्चन एतेनैव जीवति एतद्वा एतत् इति श्रुत्यनुसारेण स्वातन्त्र्येण प्राणस्य अपानस्य वा कश्चित् धारणादि परत्वं विश्व सर्वलोकेश्वरत्वं विश्वभोक्तृत्वं वा निषिध्यते श्रुत्या इतरेण तु जीवन्ति। एतेषां व्यावर्धनेन प्राणापान विलक्षणेन केनचित् जीयते न प्राणेन येन प्राणः प्रणीयते। येन प्राणः प्रणीयते तदेव ब्रह्मत्वं विद्धि येनं नेरं यदिदमुपासते तदेव ब्रह्मत्वं विद्धि नेरं यदिदमुपासते तदेव ब्रह्मत्वं विद्धि नेरं यदिदमुपासते। इहापि कठश्रुतिः अपि न प्राणेन नापानेन मर्त्यो जीवति कश्चन इतरेण तु जीवन्ति। अस्मिन्नेव उपासितौ इति ब्रह्माश्रयाधीन स्वकार्यकरणशक्तिकत्वेन च प्राणाः श्रूयन्ते। कथम् अयम् असंकुचित सकल जगद अनपेक्षेण ईशिता स्यात्। कथञ्च असंकुचित सकल भोक्ता स्यात्। कथञ्च निरंकुश प्रभवितिरि परप्रभु शब्दोक्त सकलोत्पादकः स्यात्। भो विद्यायां प्राणशब्दस्तु जीवपरः। भूमा विद्यायां प्राणः जीवात्मा वर्तते। भूमा विद्यायां प्राण इति पदेन जीवः निर्दिश्यते। मुख्य प्राणपरत्वेपि जीव इव तत्रापि सर्वाधारत्वम् औपचारिकं पितृत्वादि वचनं प्राण एव पित्रादिः न तु शरीरम् इति अन्वयव्यतिरेकाभ्यां प्रदर्शनपरम्। तदेतद्भूमविद्यां स्पष्टी भविष्यति। तस्मात् उदाहरतलिङ्गत्वयानुसारात् परब्रह्मरूपः शिव एव अयम् इति भावः न तु प्राणः। प्राणस्य एतावता सकल जगत भोक्तृत्वम् और सर्वेश्वरत्वं न सिद्ध्यति। अत्र शंका भवति। शंका क्रियते पूर्वपक्षेण ननु प्राणाग्निहोत्रमन्त्र प्रकरणामनायानाद् उपक्रमगतलिङ्गवशात् च प्राणाहुत्याराधित प्राणविषय एव अयं मन्त्र स्यात् इत्याशङ्क्य प्रकरणम् अविरोधेन संगमयति तस्य। प्राणाग्निहोत्रमन्त्र प्रकरणात् उपक्रमगतलिङ्गवशात् उपक्रमलिङ्गवशः अंगुष्ठमात्रम् अंगुष्ठमात्रे उपक्रमलिङ्गः अत्र अनवस्थितेः असंभवात् च। इदानीं पठितुं शक्यते शिवं मणिजी? जी स्वामिचरण। गृहं प्राप्तः? जी स्वामिचरण। प्राणरूपत्वेन प्राणेनि विश्रित्यानि मन्त्रेषु प्राणादिशब्दाद् अन्तर्यामि पर्यन्ताः तेषाम् अन्तर्यामिनि अपि शक्तविशेषाद्विभावः।
शक्ति अविशेषादिति भावः ननु साक्षात् तु अस्य औत्सर्गिकत्वात् प्राणे निविष्ट इत्यादि मंत्रेषु प्राणादिशब्दाः तदन्तर्यामि पर्यन्तः प्राणे निविष्टे अमृतं जुहोमि स्वाहा इत्यादि ते प्राणशब्देन प्राणं प्राणस्य या प्राणे निविष्ट नियमर्येण प्राण प्रणीयते यः प्राणेन न प्राणिति येन प्राणः प्रणीयते अत्र तस्य अंतर्यामितया निविष्टस्य अंतर्यामिनः अत्र प्राण इति शब्देन निर्देशः भवति ये अग्निहोत्रं प्राणाग्निहोत्रमन्त्रेषु तेषाम् अंतर्यामिनी अपि शक्तिविशेषादिति भावनं साक्षात् तु अस्य औत्सर्गिकत्वात् प्राणादिप्रवृत्तिनिमित्तः साक्षात् आश्रयाः मुख्यप्राणवृत्तय एव तैरविधीयेरन् प्रसिद्धिप्राचुर्यात् चेति आशंक्य साक्षात् तु अस्य औत्सर्गिकत्वात् साक्षात् प्राणः यद्यपि न स्यात् तो प्राणादि प्रवृत्ति निमित्त साक्षात् आश्रयाः मुख्य प्राणवृत्तयः तत्र गौनायः अश्वनायः इति प्र इत्यादि उपसर्गपूर्वकं प्राणः अपानः व्यानः उदानः इति छान्दोग्योपनिषदि वर्तते तो मुख्य प्राणादि वृत्तेः यत्र प्रसंगः स्यात् अवराणां प्राणानां तत्र मुख्य प्राणवृत्तैः तैरविधीयेरन् प्रसिद्धिप्राचुर्यात् तस्यैव प्रसिद्धिः तत्तु प्रसिद्धमेव प्राचुर्यात् च इति आशंक्य तेषां तद् अतिलङ्घनेन अन्तर्यामिपर्यन्तत्वेन प्रमाणमाह प्राणानाम् इति एवं मुख्यप्राणस्य अपि यदि मुख्यप्राणवृत्तयाः अपि अनेन अत्र एभ्यः मन्त्रेभ्यः अविधीयन्ते इति चेत् तत्रापि प्राणानां तेन अन्नेनाप्यायस्व इति मन्त्रशेषः प्राणे निविष्टो अमृतं प्राणे निविष्टे अमृतं निविष्टो अमृतं वा प्राणे निविष्टे अमृतं निविष्टो अमृतं प्राणे निविष्टो अमृतं जुहोमि अन्नेनाप्यायस्व इति मन्त्रेण अंगुष्टमात्रः पुरुषैकी मन्त्रात् प्राक् प्राणानां ग्रन्थिरसि इति मन्त्र आम्नायते तेन परमेश्वरं प्रति प्रार्थना क्रियते त्वं खलु प्राणानां ग्रन्थिः रचयिता निश्चितत्वेन व्यवस्थापकोऽसि अस्माकं शिक्षाक्रमेऽपि रामसाई महाभागाः पद एतत् जीवं प्राणग्रन्थिस्थं कुरु कुरु स्वाहा एवं मन्त्रः पठ्यते पंचपादिका मंत्रेषु जी ये मता आरभट्या आचार्यैः यद् सिद्धान्तितं जी योगतन्त्राम् अपय्य दीक्षित प्रवृत्तिभिः तत् सर्वं तस्य प्रवर्तनं भवति आम्नायेषु आम्नाय मन्त्रेषु तैः पंचपादिका मन्त्रेषु ये भवति अमृतेश्वरी अमृतेश्वरी पंचपादिकायां पंचमी पादिका भवति पादुका तत्र भवति जीवं प्राणग्रन्थिस्थं कुरु कुरु स्वाहा जीवं प्राणग्रन्थिस्थं कुरु कुरु स्वाहा तत्र उपनिषत्सु एवं न भवति उपनिषत्सु एवं वेद प्राणः प्राणस्य प्राणस्य ग्रन्थिरसि प्राणानां ग्रन्थिरसि अस्मिन् मन्त्रे आम्नायते वै प्राणानां ग्रन्थिरसि इति मन्त्रोच्चारणेनैव जीवः प्राणेन ग्रथितं न भवति तयैव अत्र सर्वत्र आचार्यत्वं भवति लब्धागमस्य तो जीवं प्राणग्रन्थिस्थं कुरु कुरु स्वाहा इति मन्त्रं तान्त्रिकानां प्रयोगे प्राणस्य ग्रन्थिरसि इत्यस्य वेदे एवं सिद्धान्तितं और जीवं प्राणग्रन्थिस्थं कुरु कुरु स्वाहा इत्यस्य अनुष्ठेयः पक्षः वर्तते त्वं खलु प्राणानां ग्रन्थिः रचयिता निश्चितत्वेन व्यवस्थापकोऽसि अतस्त्वम् अन्तःकः संहारकर्ता रुद्रो भूत्वा मां प्राविश निविष्टो अमृतं निविष्टो प्राणी निविष्टो अमृतं मा प्राविश शिवो मा प्राविश अप्रदाहाय एवं प्राणाग्निहोत्रोपनिषत् पृथकपि वर्तते प्राणाग्निहोत्रं महोपनिषद महानारायणीयोपनिषद यद्वा पवेद शाखोक्त
भोजनविधानेपि यद्वर्तते तं पुरस्कृत्य अस्य एतेषां सूत्राणां और भाष्यस्य व्याख्यानस्य वा सम्यक् संगतिः लगति संगतिर्भवति तेन कालाग्निरुद्रात्मना रूपेण अशितं अन्नं पक्त्वा अन्नवीर्येण मामाप्यायितं कुरु मां शिवो माप्यायतेन अन्नेन माप्यायस्व आप्यायस्व अस्मिन् ओप्यायी धातु वर्तते ओप्यायी आप्लावने जी स्वामी पद माम आप्यायस्व माम तृप्तं कुरु एवमेव अर्थः भविष्यति अन्यत् किमपि वा ओ अप्यायी ते स्वामी ओप्यायी एव शिवो मा विश्वाहाय यप्रदाहाय भवति ये भोजने किम् इदानीं शिवमणिः सन्ति जी स्वामीचरण अनेन यदि अनया विधिना अश्नीयते भोजनं क्रियते तर्हि एसिडिटि न भवति जी शिवो वा प्रविश अप्रदाहाय प्राणाहुतिमन्त्रैः प्रार्थितं भोजनानन्तरं जठराभिर्मर्शनम् भोजनानन्तरं ये भवता कदाचित् भोजनविधानेन भोजनं क्रियते न वा न क्रियते न क्रियते स्वामी भोजनानन्तरं आचमनं क्रियते उत्तराचमनं किं भवति अमृताभिधानमसि स्वाहा जी स्वाहा तदनन्तरम् अमृतावधानमसि स्वाहा तदनन्तरं हस्तौ प्रक्षाल्य करोदुवर्तनानन्तरं चक्षूंसि प्रवृज्यन्ते तच्चक्षुर्देवहितः पुरस्तात् इति मन्त्रेण शुक्लयजुर्वेदीयानां भोजनविधिः वर्तते जी स्वामीचरण अंगुष्ठमध्यमाभ्यां चक्षूंसि प्रवृज्यन्ते तदनन्तरं भवति तुन्दब्रजः तुन्द जठरस्य अभिमर्शनं भवति तदनन्तरं सर्वान्ते भवति अंगुष्ठमात्रः पुरुषः अंगुष्ठं च समाश्रितः ईशानः भूतभव्यस्य विश्वं प्रीणाति विश्वभुक् इत्यनेन दक्षपादाङ्गुष्ठम् अभिमृश्यते जनैः भोजनविधिः एव न ज्ञायते जी स्वामीचरण ब्राह्मणाः भोजनविधिपूर्वकं भोक्तुं न शक्नुवन्ति अन्यत् तत्र किं यष्टायष्टे कुत्र ब्राह्मणः उपमारिता जी कुरुक्षेत्रे कुरुक्षेत्रे ब्राह्मणाः कुट्टिताः केनचित् यजमानेन राजभटेभ्यः तर्हि एव कुट्टिता यतोहि ते भोजनविधानं न जानन्ति ये ब्राह्मणाः भोजनं जानन्ति भोजनानन्तरं ये इति कृत्यं चक्षुंसि प्रव्रजन्ति और उदरं भोजनानन्तरं अभिमर्शनमन्त्रेण अत्र पौराणिकाः और स्मार्तपक्षे तु ये किं भवति ये चक्षुंसि तु शर्यातिं च सुकन्यां च भृगुं च्यवनमश्विनौ भोजनान्ते स्मरेत् नित्यं तस्य चक्षुर्न हीयते और तत्र पंचेते सुखपाचेन किं भवति ये भोजनान्ते स्मरेन् नित्यम् अगस्त्यं कुम्भकर्णं च शनिं च वडवानलम् आहार परिपाकाय संस्मरामि भृगोत् मृगोदरं यातापि च भक्षितो येन वातापि च महाबला समुद्रः शोषितो येन समयगस्तु सीदतु सोऽगस्त्यः मे प्रसीदतु अगस्त्यस्य स्मरणान्य भीमवृकोदरः बडवानलः हनुमान् एतेषां स्मरणं कृत्वा उदरस्य अभिमर्शनं क्रियते भुक्तान्नपरिणामकृतदेहाप्यायनेन प्राणानां निश्चलता देहे अवस्थानस्थये रुद्ररूपेण अन्तः प्रकृततया सन्निधानं प्रार्थ्यते रुद्रेण अन्तः पृक्तं रुद्रेण कालाग्निरुद्रेण ये भुक्तं पीतं तत्सर्वं जीर्यते येषु कृष्णयजुर्वेदीयानां भोजनविधाने तेषां मन्त्राणां विनियोगः वर्तते अनुष्ठानं वर्तते
तो येषाम् अग्निहोत्रमन्त्राणाम् अनुष्ठानेन प्राणस्यैव मुख्यत्वं ब्रह्मरूपत्वं अत्र अभिप्रेतं न तु अनवस्थितेः इति तत्र प्राणस्यैव मुख्यत्वं न तु परमेश्वरस्य ब्रह्मणः इति वा पूर्वपक्षः एतावता महता आरवट्या निवारितः। इदानीं स्वपक्षः स्थाप्यते। लिंगम् उपपादयति अंगुष्ठमात्रम् अंगुष्ठपरिमाणरूपम् उपास्यगतं तदुरूपावच्छेदेन अंगुष्ठसमाश्रयणम् अंगुष्ठपरिमाणत्वं च उपपद्यते। जठरः विमर्शनानन्तरं दक्षिणपादाङ्गुष्ठे पाणिजलाश्रवणार्थे अयं मन्त्रः। किन्तु अस्माकं पक्षे कश्चित् मन्त्रशाखा वेदेन मन्त्रे भेदः वर्तते। यदि विधिपूर्वकं कदाचित् श्रूयते यजमानस्य फलं तर्हि एव न भवति, यतो हि ब्राह्मणेभ्यः ब्राह्मणभोजनविधिः न ज्ञायते इति भावः। जठराविमर्शनानन्तरं दक्षिणपादाङ्गुष्ठे पाणिजलश्रावणार्थे अयं मन्त्रः। ततश्च ब्रह्माण्डवायोः तच ब्रह्माण्डमूलभूत आधारलोकस्य कालाग्निरुद्रात्मना दक्षिणे यक्षिणी दक्षिणे पादाङ्गुष्ठे कालाग्निरुद्रः निवसति। कालाग्निरुद्रः ब्रह्माण्डस्य मूलभूतः। सर्वादौ किं वर्तते? कालाग्निरुद्रः। कालाग्निरुद्रः पुराणादिषु आगमेषु अपि रक्तवर्णं मण्डूकाकारः भवति। कालाग्निरुद्रः तस्योपरि भवति कालाग्निरुद्रः मण्डूकाधारः मण्डूकस्य उपरि भवति कूर्मपृष्ठः। कूर्मः भवति बहु योजनविस्तीर्णः। यस्तस्य कूर्मस्य उपरि भगवान् अनन्तः स्थितः, स तु कूर्मः न जाने कियत् कोटियोजनविस्तीर्णं स्यात्। तस्योपरि अनन्तः, अनन्तस्य फणोपरि पृथिवी, पृथिव्यां कैलासः, कैलासल इत्यादि पृथिव्यां सर्वं प्रतिष्ठितम्। अत एव तस्मिन्नेव सर्वं प्रतिष्ठितम्। एतेषां कमठ, पृथिवी, वराह, अनन्त एतेषामपि आधारकत्वात् सर्वभूत आधारलोकस्थितः पाताले स्थितः कालाग्निरुद्रात्मना पिण्डाधारभूते पादाङ्गुष्ठे परमेश्वरं ध्यात्वा तत्प्रीत्यर्थं पाणिजलश्रावणम् अनेन मन्त्रेण कर्तव्यम् इति अस्मिन् अर्धे मन्त्रः पर्यवस्यति। ननु विश्वभिकुतं प्राणवायोः न सम्भवति इति उक्तं तद् अनुपपन्नम्। इदानीम् एका शङ्का क्रियते। सा शङ्का कुतस्मात् प्राप्तस्य शङ्कायाः अत्र पूर्वपक्षः यदानीं पूर्वपक्षः सुव्यवस्थितं स्यात् तदानीं तस्य कुतस्मात् शङ्का जायते इत्यपि ज्ञापयितुं शक्यते। विश्वभुक्तं प्राणवायोः न सम्भवति यद्भवता प्रोक्तं तदनुपपन्नम्। सर्व एव हार्योजनस्य लिप्सन्त इत्यत्र सर्वशब्द सोमयागे कर्मकर्तृत्वेन प्रकृतेषु इव अत्र विश्वशब्दस्य हविष्ट्वेन प्रकृतेषु प्राणाहुतिद्रव्येषु संकोचसम्भवा। विश्वं प्रीणाते विश्वभोग इत्यत्र विश्वं नाम सम्पूर्णं सप्तलोकात्मकं चतुर्भुवनात्मकं विश्वम् इति अर्थः नापि क्रियते चेत् विश्वं नाम यत्किमपि प्राणे आहुतयः प्रास्यन्ते तान् सर्वान् भुङ्क्ते। तत्र सर्वेऽपि अर्थे विश्वम् इति पदं प्रयुज्यते। हारियोजनभक्षणे निरङ्कुशये हारियोजनश्रमे हारियोजनं सर्व एव हारियोजनस्य लिप्यन्त इत्यत्र लिप्सन्त इति अत्र सर्वशब्दस्य सोमयागे कर्मकर्तृत्वेन प्रकृतेषु सर्व एव तत्र सर्व इति पदेन यथा सोमयागे सर्व एव हारियोजनस्य लिप्सन्त इत्यस्मिन् सर्वपदं सोमयागे कर्मकर्तृत्वे प्रकृतेषु इव अत्रापि विश्वपदं हविष्ट्वेन प्रकृतेषु प्राणावपि द्रव्येषु संकोचसम्भवात् इत्याशङ्क्याः प्राणवायोः। प्राणस्यैव मुख्यं
मुख्यत्वं स्यात् ब्रह्मणः कल्पनायाः किं प्रयोजनं परमेश्वरस्य वा कल्पनाया किं प्रयोजनम् अनेन मन्त्रेण हेतु यदि विश्वं प्रीणाति विश्वभुक् इति अस्मिन् पदे विश्वम् इत्यनेन यावत् भुक्तं पीतं प्राणेषु या आपदयः प्रास्ताः तान् सर्वान् भुङ्क्ते और प्रीणाति इत्येव अर्थः क्रियताम् आर्योजनवक्षणे निरङ्कुश सर्वपुरुषान्वया संभवात् प्रकरणं संकोचकम् अङ्गीकृतम् अस्मिन् प्रकरणे संकोचः यतो हि निरंकुश सर्वपुरुषान्वयः तत्र न संभवति सर्व एव हार्योजनस्य लिप्सन्ता इति तत्र सोमयागे ये दीक्षिताः ते लिप्सन्ते सर्वेषां तत्र प्राणिमात्र सामान्यस्य तत्र लिप्सा न भवति इत्येव वक्तुं समीचीनम् इह विश्वभुक् इत्यस्य असंकुचित सकल हव्यकव्य भोक्तृ परमेश्वर विषयत्वं संभवात् किन्तु अस्मं विश्वं प्रीणाति विश्वभुक् तत्र विश्वपदस्य द्विवारम् अनुवृत्तिः विश्वं प्रीणाति विश्वभुक् इति अनेन असंकुचिते अर्थे अत्र विश्वम् इति पदं प्रयुक्तम् सकलहव्यकव्य भोक्तृ परमेश्वर विषयत्व संभवात् न प्रकरणं संकोचम् अङ्गीकर्तव्यम् इति भावः अपराशंका ननु अत्र अंगुष्ठमात्रस्य परमेश्वरस्य उपास्यत्वं व्यवहृतं तदनुपपन्नम् अंगुष्ठमात्र पुरुषः प्राणाग्निहोत्र अंगुष्ठमात्रस्य पुरुषस्य ये किं मध्ये वामन आस्केषाञ्चित् मते अपानः अस्यते प्राणः अस्यते ऊर्ध्वम् अपानः प्रत्यगस्यति मध्ये वामनः आसीन विश्वे देवा उपासते अत्र वामन इत्यनेन अंगुष्ठपरिमितं भवति तत्र पूर्वम् अस्माभिः अस्य अर्वकौकत्वात् अस्मिन् सूत्रे अस्य निराकरणम् अस्य अर्वकौकत्वम् इत्यत्र आकाशस्य केवलं तत्र संकुचितत्वं यद्वा आकारे किञ्चित् तत्र किं परिचिन्नत्वम् अस्माभिः निराकृतम् अस्य अध्ययनावसरे निराकुर्वन्नधिकरणार्थम् उपसंहरति प्राणाग्निहोत्र कर्मान वै देवता रूप परमेश्वर प्रकाशकानां मंत्राणाम उपास्य समर्पकत्वा अभावात् ये कर्मान वै देवतानां स्वरूप परम प्रकाशन पराणां मंत्राणाम उपास्य समर्पकत्वं न भवति इति आशंकां निराकुर्वन् अधिकरणार्थम् उपसंहरति अच्छा प्राणाग्निहोत्र कर्मान वै देवता रूप परमेश्वर प्रकाशकानां मंत्राणाम उपास्य समर्पकत्वाभावात् परमेश्वरस्य उपास्यत्वम् अंगुष्ठमात्र इति उक्त्या व्यवहितं न उपपन्नम् अनुपपन्नम् इति शंकां निराकुर्वन् अधिकरणार्थम् उपसंहरति अथ इति कर्माराध्यत्वेन प्रतिपाद्यस्यापि कर्मकाले ध्यातव्यम् अस्ति इत्येतावत् उपास्यत्वम् उक्तं न विरोध इति भावः कर्मकाले भोजनकाले कर्मान्वयी देवता विचारात्मकस्य अधिकरणस्य मुमुक्षुपास्य विचारात्मके अस्मिन् शास्त्रे प्रवर्तनस्य फलं वैश्वानराधिकरणे प्रदर्शयिष्यामः वैश्वानराधिकरणः अग्रे भविष्यति तत्र मुमुक्षु उपास्य विचारात्मके अस्मिन् शास्त्रे प्रवर्तनस्य किं फलं तत्र वैश्वानराधिकरणे प्रदर्शयिष्यामः अत एव जाठरः तत्र जाठराग्नि अस्य वैश्वानराधिकरणम् अपि बहु विस्तीर्णं वर्तते इति अनवस्थित्यधिकरणम् अनवस्थित्यधिकरणम् एकसूत्राधिकरणम् एतत् एतावता अनवस्थितेः प्रीणाति विश्वभुगिरि प्राणः प्राणान्यहोत्रपूज्य स्यात् भोक्तृत्वम् अस्ति तस्य अपि यत्तारो वह्निमारुतौ इति हि विश्वेशभुक्तम् इत्यादि स्थानादिव्यपदेशाच्च सूत्र अंतरादिकं भगवत्पादमते अंतर्भूत स्थानादिव्यपदेश इत्यन्येषां पृथ्व्यादिस्थानानां नामरूपादित्यस्य अर्थः कृतम् श्रुतिषु परमात्मन एव विवदेशनार्थं सर्वगतस्यापि ब्रह्मण उपलब्ध्यर्थं स्थानविशेषोपपत्तेः विरोधाभावात्
विरोधाभावात् अक्षिस्थानत एव ब्रह्मणोपद्यते। भगवतां भाष्यकाराणां मते सर्वव्यापकः अपि परमात्मा यथा दक्षिणे दक्षिणीयरिकम् उपलभ्यते एवं अत्रापि स्थानादि उपदेशः इत्यस्य अधिकरणस्य अर्थः कृतः। किन्तु अत्र स्थानादि उपदेशात् इत्यस्य अर्थः अंगुष्ठमात्रः पुरुषः अस्य मन्त्रस्य अर्थं पुरस्कृत्य अस्य अर्थः क्रियते श्रीकण्ठाचार्येण और अनुरूपं व्याख्यातुं शिवार्गमन दीपिकाकारेण। अक्षयपुरुषः रामानुजमते अंतर उत्पत्ति इत्यारभ्य अनवस्थितेर संभवाग्नेतरः इत्यन्तं सूत्रषट्कै एकाधिकरणम्। अनवस्थितेर संभवाचिति एक सूत्राधिकरणं न स्वीकृतं, किन्तु अंतर उपपत्ति इत्यादि आरभ्य अनवस्थिते इति सूत्रषट्कैः एकाधिकरणम्। अर्थवर्णने परः श्रीकण्ठमतानुसारेणैव अत्र भगवत्पादमदवत् अक्षन्तः श्रूयमाणः प्रतिबिम्बात्मा वा जीवो वा इन्द्रियाधिष्ठात्री देवता वा परमात्मा वा इति चतुर्विध एव। ये रामानुजभाष्ये एवं अस्य व्याख्यानं कृतं। सिद्धान्तस्तु न परमात्मा प्रतिबिम्ब देवता जीवेषु एकतमस्य एव अक्षन्तर श्रूयमाणत्वात् न परमात्मा इति पूर्वपक्षः। सिद्धान्तस्तु यथावत् वर्तते। निरुपाधिक अमृतत्वा अभयत्व सर्व संयद्वामत्वादीनां वेभ्यः एतदमृतमभयम् एतद्ब्रह्मेति इत्यस्मिन् मन्त्रे वामनी भावनी इत्यादि मन्त्रस्यापि मन्त्रभागस्यापि अत्र अध्याहारः क्रियते। परमात्मनि एव उपपत्तेः अंतर परमात्मा एव इति रामानुजीयानां मतम्। आनन्दतीर्थमते अक्षिस्थपुरुषः अग्निर्वा विष्णुर्वा इति संशय तस्मिन्नेव प्रकरणे अग्निना एव आदित्य पुरुषोऽहमस्मीति कार्यमण्डलस्य विधानात् येष सौम्य ते अस्मद्विद्याशास्त्रविद्वोक्ष्य इति तत्र अग्नौ इति आत्मविद्यातः यत्र स्पष्टं न लिखितम्। अन्तरुपत्ते अंतर य एषोक्षिणी पुरुषः इत्युक्तः स चक्षुरन्तस्थो विष्णुरेव न तु अग्निः। कुतः उपपत्तेः एतदमृतत्व शब्दादीनाम् अन्तरे श्रवणात् तेषां च विषये विष्णौ एव उपपत्तेः विष्णुरेव किं भवति अन्तरेक्षणे पुरुषः। स्थानादि उपदेशः ब्रह्मस्थानभूत अक्षिशक्तिः दरिष्ठात्र शक्तिः अक्षिस्थपुरुषसम्बन्ध अक्षिस्थानसमत्वादेः उपदेशात् अक्षिस्थो विष्णुः अक्षिस्थः पुरुषः विष्णुरेव इति आनन्दतीर्थय्यानां मतम्। इदानीम् अन्तर्याम्यधिकरणं श्वतः प्रवर्तयिष्यते। यदि अंतर्यामी ब्राह्मणः अधीयते बृहदारण्यके तर्हि अस्य सुकरतया अवगतिः स्यात्। यतोहि सर्वेपि मंत्राः और मंत्रार्थः यदि उपस्थितः तर्हि एव अधिकरणस्य अर्थः सूत्राणाम् अर्थः सम्यक् लगति। ओम नमोऽहं पदार्थाय लोकानां सिद्धिहेतवे सच्चिदानन्दरूपाय शिवाय परमात्मने ओम नमः शिवाय सततम् पंचकृत्य विधायिने चिदानंद घन स्वात्मा परमार्थ वाह वाह।